आत्मने नमः। श्रीमद्भगवद्गीता अथ विनियोगः। ॐ अस्य श्रीमद्भगवद्गीता मालामन्त्रस्य भगवान् वेदव्यास ऋषिः अनुष्ठुप्छन्दः श्रीकृष्णः परमात्मा देवता अशोच्यानन्वशोचस्त्वम् प्रज्ञावादांशभाषसे इति वीरम् सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति शक्तिः अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुच इति कीलकम् श्रीकृष्णप्रीत्यस्य पाठे विनियोगः। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः इत्यङ्गुष्ठाभ्यां नमः। रजैनं क्लेदयन्त्यापो दशोषयति मारुतः इति तर्जनीभ्यां नमः। अच्छेद्योऽयमदाह्यो मद्येभ्यो शोष्य एव च इति मध्यमाभ्यां नमः। नित्यः सर्वगतस्थाणु रचलोऽयं सनातनः इत्यनामिकाभ्यां नमः। पश्य मे पार्थरूपाणि शतशोथसहस्रश इति कनिष्ठिकाभ्यां नमः। नानाविधानि दिव्यानि नानावर्णाकृतीनि च इति करतलकरपृष्ठाभ्यां नमः। इदनान्यासः नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः इति हृदयाय नमः। न चैनं क्लेदयन्त्यापो न शोषयति मारुतः इति शिरसे स्वाहा। अच्छेद्योऽयमदाह्यो मक्लेभ्यो शोष्य एव च इति शिखायैव षट्। नित्यः सर्वगतस्थाणु रचलोऽयं सनातनः इति कवचाय हुम्। पश्य मे पार्थरूपाणि शतशोथसहस्रश इति नेत्रत्रयाय बहुषट्। नानाविधानि दिव्यानि नानावर्णाकृतीनि च इति यत्रायः ध्यानम्। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतरामायणम्
वन्दे जगद्गुरुं भीष्मात्तोणकटाजयद्रथजला गन्धारनीलोत्पला शल्याग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तका केशवः शल्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितम् लोके सज्जनषट्पदैरहरः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमला प्रध्वंसिनः श्रेयसे करोति वातालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् गीतामाहात्म्यं गीताशास्त्रमिदं पुण्यं यः पठेत्तयतः पुमान् विष्णोः पदमवाप्नोति भयशोकादिवर्जितः गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च नूतनं पुंसाञ्जलस्नानन्दिने दिने सकृद्गीताम्भस्नानं संसारमलनाशनम् कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्मार्विनिःसृता सर्वस्वं विष्णोर्वक्राद्विनिःसृतम् गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत् शास्त्रं देवकी पुत्रगीतम् एको
मनसा पश्यन्ति योगिनो यस्या